श्री गुरुचरणारविन्दाख्यान नमः। श्रीरामचंद्र परब्रह्मण्यं नमः। चूडामणि कृतविदुः वलयीकृतवासुकिः भवो भवतु भोग्याय लीलाताण्डव पंडितः रवि आकाशशरीरिणां साधर्म्यं ग्रन्थः आकाशशरीरिणाम् अध्याप्यवृत्तिः क्षणिकः विशेष गुण इष्यते। आकाशम आकाश शरीरे आकाश आत्मनि अध्यात्मवृत्तिः क्षणिकवृत्तिः च साधर्म्यम् इत्युक्ते। अध्यात्मवृत्तिः इत्युक्ते स्वात्यन्ताभावसमानम्। यत्र भावः वर्तते तत्र क्वचित् देशे अभावः अपि वर्तते। भाव अभावः द्वयमपि वर्तते चेत् अध्यात्मवृत्तिः। क्षणिकत्वं किं भवति? तृतीयक्षणं वृत्तिध्वंसं कृतवती। अर्थात यः क्षणद्वयं तिष्ठति तृतीयक्षणे नश्यति तस्य ध्वंसप्रतियोगित्वं वर्तते इत्युक्ते क्षणद्वयं सः क्षणः। एवम् आकाशे विशेषगुणः शब्दः। शब्दः क्षणद्वयं तिष्ठति क्षणत्रये नश्यति। तदैव आत्मने विशेषगुणः ज्ञानं क्षणद्वयं तिष्ठति क्षणत्रये नश्यति। अतः ये द्वयोरपि क्षणिक विशेषगुणः क्षणिकः गुणः अपि वर्तते। अव्याप्यवृत्तिः अपि वर्तते। यतः आत्मनः ज्ञानम् उत्पद्यते शरीर अवच्छेदेन उत्पद्यते। यदा आकाशे देशावच्छेदेन शब्दः उत्पद्यते। यस्मिन् देशे उत्पद्यते तत्र एव श्रूयते, अन्यत् देशे न श्रूयते, बहुदूरं न श्रूयते। यस्मिन् काले उत्पद्यते कालावच्छेदेन अपि तस्मिन् काले एव श्रूयते। तच्छब्दः अन्यत् काले न श्रूयते। अतः देशकालावच्छेदेन तत्र अध्यात्मवृत्तिः शब्दस्य। एवं ज्ञानमपि यस्मिन् आत्मा इत्युक्ते यस्मिन् जीवे यस्मिन् वर्तते ज्ञानं सर्वत्र सर्वेषामपि आत्मनां एवं न भवति खलु। शरीरावच्छेदेन ज्ञानस्य उत्पत्तिः भवति। अन्यथा सर्वेषामपि सुखम् इत्युक्ते सुखमेव भवेत्, दुःखम् इत्युक्ते दुःखमेव भवेत्, ज्ञानम् इत्युक्ते ज्ञानमपि एकविधः इच्छा सर्वमपि भवति। तावत् न भवति। अतः संस्कार धर्माधर्मयोः फलाफलेन फलाफलाभ्याम् अस्माकं भोक्तव्यम् अस्ति, सुखं वा दुःखं वा एतत् सर्वम्। अतः शरीरावच्छेदेन आत्मनि अपि ज्ञानं जन्यते। अतः ज्ञानमपि क्षणद्वयावस्ति, तृतीयक्षणे नश्यति। अतः द्वयोः अपि विशेषगुणः आकाशस्य विशेषगुणः गुणः शब्दः, तदेव आत्मनः विशेषगुणः। क्षणद्वयवृत्तित्वात् क्षणिकः तृतीयक्षणे नश्यति इति क्षणिकवृत्तित्वं तेषां वर्तते इत्युक्तम्। अतः तदा ग्रन्थकारः योग्य विभु विशेषगुणानां सूत्रवर्ति विशेषगुणनाश्यत्वम् इति। यदि वयं वदामः अत्र एकैकशब्दं किमर्थं प्रयुक्तम् इति पश्यामः। विशेषगुणानां सूत्रवर्ति गुणनाश्यत्वम् इति वदामि। यदि विशेषगुणः अस्ति तदनन्तरं यः जायते गुणः तेन गुणेन विशेषगुणः नश्यति चेत् लक्षणसमन्वयः भवति। यदि उदाहरणं पश्यामः, घटम् उत्पद्यते, घटे रूपमस्ति, रूपानन्तरं संयोगः, रूपमपि गुणं, रूपं विशेषगुणः उत्तरवर्ती तदनन्तरं जायमानः ज्ञानः गुणः। तदनन्तरं संयोगः तत्र जायते चेत् तेन द्वितीय गुणेन संयोगेन प्रथमगुणं तत् रूपस्य नाशः। एवं भवति वा? घटरूपे संयोगः भवति चेत् रूपस्य नाशः कदापि भवति वा? न भवति खलु। अतः कारणम् अस्ति, उत्तरवर्ती गुणम् अस्ति तत्र, किन्तु प्रथमगुणस्य रूपस्य नाशः न भवति। अतः तत्र व्यभिचारः। तदा किं वदति ग्रन्थकारः? तदर्थं नाशपदेन विभुविशेषगुणं स्वीकरणीयं। यः नश्यत्वम् इति उक्तं खलु, नाशपदेन विभुविशेषगुणमेव स्वीकरणीयं भवति।
विभु विशेषगुणम् इत्युक्ते विशेषगुणः रूपरसादयः विशेषगुणाः इति। अतः विभु, तत्र विभु इत्युक्ते किं भवति, विभुसमवेताः यः गुणाः, विभु विशेषगुणाः विभुसमवेताः गुणाः विशेषगुणाः स्वोत्तरवर्तिगुणेन नश्यति इति वयं स्वीकर्तुं शक्यते। विभुसमवेतगुणत्वं संख्यापरिमाणेषु वर्तते। संख्या आत्मनि अपि अस्ति, संख्या आकाशे अपि अस्ति, विभुपरिमाणेषु तत्र आकाशे आत्मनि विभुपरिमाणः तत्र वर्तते इति कारणात् विभुसमवेताः भवन्ति तत्र। अतः संख्या वा परिमाणं भावना के संस्कारः अपि विभुविशेषगुणं तेषां वर्तते। अतः संस्कारस्य नाशः, संस्कारानन्तरं यदि ज्ञानः उत्पद्यते, अन्यज्ञानम् उत्पद्यते चेत् तदा विभुविशेषगुणः स्यात् संस्कारः, तस्य अनन्तरं ज्ञानम् उत्पद्यते। ज्ञानेन तस्य संस्कारस्य नाशः स्यात्, नाशः भवति वा इति चेत् तत्रापि न भवति, तत्रापि अन्वयव्यभिचारः इति कारणम् अस्ति। कार्यं न सिद्ध्यति, अतः अन्वयव्यभिचारः। कारणसत्त्वे कार्यासत्त्वं, तत् व्यभिचारः, अन्वयव्यभिचारः। अतः विभुविशेषगुणत्वेनापि संस्कारे तत्र दोषवारणं भवति वा इत्युक्ते न भवति। अतः एव योग्यपद इति योग्यविभुविशेषगुणं स्वोत्तरवर्ति विशेषगुणनाश्यत्वम् इति उक्तम्। योग्यम् इत्युक्ते, योग्यः इत्युक्ते प्रत्यक्षे योग्यः, प्रत्यक्षयोग्यः। संस्कारः अतीन्द्रियगुणः, प्रत्यक्षं भवति वा न भवति। अतः योग्यविभुविशेषगुणं संस्कारः, योग्यगुणं विभुविशेषगुणं संस्कारः, किन्तु योग्यविभुविशेषगुणः न संस्कारः। अयोग्यविभुविशेषगुणः यतः द्रष्टुं न शक्यते अतीन्द्रियत्वात्। अतः योग्य इत्युक्तत्वात् अयोग्यवशात् सः संस्कारः न नश्यति इति तत्रापि वारणीयम् उक्तम्। यदि योग्यविभुगणः योग्यविभुगणनाशं प्रति सोत्तरवर्ती गुणः कारणम् इति वदामः। योग्यविभुगुणः घटात्मगतं द्वित्वम्, अपेक्षाभूते घटात्मकता आत्मनि वर्तते खलु। अयं घटः इति द्वित्वादिकम् उत्पद्यते, तदा घटात्मगतं द्वित्वं। संख्या आत्मनि वर्तते, अतः संख्यायाः विभुसमवेतत्वम् अस्ति। द्वित्वस्य विभुसमवेतत्वम् इति वेदं यदा स्वीकुर्मः, द्वित्वोत्पत्तेः अग्रिमक्षणे द्वित्वनाशः, तदा अतः विशेषपद उपादानम्। तदा द्वित्वस्य विशेषगुणः अस्ति, अतः एव किम् उक्तं, विभुविशेषगुणत्वनाशं प्रति तत्र किं वद विशेषगुणत्वं, योग्यविभुविशेषगुणानां स्व उत्तरवर्ति विशेषगुणस्यैव नाश्यकत्वं। द्वित्वस्य विशेषगुणत्वं नास्ति इति कारणात् तत्र दोषः न भवति। योग्यविभुगणनाशं प्रति विशेषगुणः एव कारणम् इति वदामः, स्वोत्तरवर्ती इति न वदामः। तदा ज्ञानम् अस्ति, ज्ञानेन इच्छा उत्पद्यते, इच्छया कृतिः, ज्ञानं प्रथमम् उत्पन्नं, ज्ञानानन्तरं ज्ञानेन इच्छा द्वितीयम् उत्पन्नं। यदि विभुगुणं प्रति, विभुविशेषगुणं प्रति विशेषगुणं कारणम् इति वदामः, ज्ञानम् अस्ति विशेषगुणम्, इच्छापि विशेषगुणं, ज्ञानानन्तरम् इच्छा वर्तते, किन्तु स्वोत्तरवर्ती न वदामः, ज्ञानेनापि इच्छायाः नाशः स्यात्, किन्तु तदा भवति वा न भवति, इच्छया एव ज्ञानं नश्यति। अतः एव स्व उत्तरवर्ती इति पदस्य आवश्यकता अस्ति। उत्तरविशेषगुणेनैव पूर्वपदे वर्तमानः विभुविशेषगुणः, उत्तरविशेषगुणेन स्व उत्तरवर्ती विशेषगुणेन विभु विशेषगुणस्य, प्रथमे स्थित विभुविशेषगुणस्य नाशः भवति। अत्र कार्यकारणः अधिकरणं नश्यमानः गुणः, नाशः प्रतियोगितासम्बन्धेन कुत्र वर्तते, प्रतियोगिता पूर्वत्वसम्बन्धेन अत्र ज्ञानम् अस्ति,
उत्तरवर्तिसम्बन्धेन इच्छावृत्तिः उत्तरवर्तिना इच्छया ज्ञानस्य नाशः इति यदि स्वोत्तरोत्पन्न विभुगुणम् एव स्यात् तत्र विशेषगुणम् इति न वदामः स्वोत्तरवर्ति विशेषगुणम् इति न वदामः स्वोत्तरवर्ति गुणः गुणस्य गुणेन नाशः इति वदामः ज्ञानं ज्ञानानन्तरं संयोगः उत्पद्यते संयोगः इति गुणः ज्ञानं विभुविशेषगुणः विभुविशेषगुणस्य ज्ञानस्य संयोगे स्वोत्तरवर्ति गुणेन नाशः स्यात् यदि संयोगः भवति चेत् ज्ञानस्य नाशः भवति वा न भवति संयोगेन ज्ञानस्य नाशः तु तत्र न भवति अतः विशेषगुणत्वं तत्र यतः विशेषगुणत्वं संयोगस्य सामान्यगुणत्वम् अस्ति विशेषगुणत्वं नास्ति अतः तत्र आत्मनि यदा समन्वयः क्रियते शरीरावच्छेदन उत्पत्तिः इति वदामि घटावच्छेदेन नाशः अतः अध्यात्मवृत्तिः पृथिवी आदौ रूपादिविशेषगुणात् अध्यात्मवृत्तिः अज्ञातम् इत्यस्य पूर्वपक्षेण उक्तं स्यात् न च रूपादीनामपि कदाचित् तृतीयक्षणे नाशसम्भवात् क्षणिकविशेषगुणवत्वं क्षित्यादावति व्याप्तमिति वाच्यम् इति घटः अस्ति घटे रूपं घटः द्वितीयक्षणे नष्टः उत्पन्नः घटः द्वितीयक्षणे नष्टः तत्र रूपं वर्तते वा यद्यपि भवता उक्तं रूपं क्षणिकं नास्ति रूपगुणाः तत्र क्षणिकम् इत्युक्ते तृतीयक्षणे नश्यन्ति रूपं तृतीयक्षणे नश्यति रूपप्रसादेन रूपम् इत्युक्ते वत्सरपर्यन्तमपि वर्तितुं शक्यते रूपस्य दशवत्सराण्यपि रूपस्य वयं द्रष्टुं शक्नुमः एव अतः रूपस्य द्वितीयक्षणे नाशः कथम् अभूत् यतः धर्मिनाशात् धर्मिनाशात् धर्मस्य नाशः एव नास्ति चेत् तद् व्यक्तिगतघटे एव रूपस्य नाशः सर्वमपि रूपं द्वितीयक्षणे नश्यति इति वर्तते वा इति नास्ति किन्तु पूर्वपक्षाणाम् आक्षेपः एवम् आसीत् यद्रूपं क्षणद्वयमेव तिष्ठति खलु तद्रूपमपि तृतीयक्षणमिति ध्वंसप्रतियोगी अतः पृथिव्यापि नश्यति तदा उच्यते रूपवृत्तिविशेषः क्षणद्वयं तिष्ठेत् किन्तु रूपं सर्वमपि क्षणद्वयं तिष्ठेत् इति निर्बन्धः नास्ति अत्र सामान्यरूपेणैव उक्तं विशेषगुणं न स्वीकृत्य तत्र विशेषरूपेण नियुक्तम् इति तत्र विशेषरूपेण तस्मिन्नेव घटे तदा अभूत् सर्वत्र अन्यत्र सर्वत्र तु घटे रूपं वर्तते इति शब्दत्वादिजातेः क्षणद्वय अवस्थायि पदार्थे शब्दत्व जातिमत् यदि स्वीकुर्मः वयं जातिमत् शब्दत्वादिजातेः शब्दे शब्दत्वं ज्ञानं वर्तते खलु जातेः क्षणद्वय अवस्थायि पदार्थे तिष्ठति क्षणद्वयमेव तिष्ठन्ति ते सर्वे अतः त्रिक्षण अवस्थाय पदार्थे शब्दत्वं न वर्तते क्षणत्रयं तु किमपि न रूपत्वजातिः द्विक्षणावस्थायी त्रिक्षणावस्थायी पदार्थेपि वर्तते खलु यदा घटः द्वितीयक्षणे नष्टः तत्रापि द्विक्षणावस्थायी घटेपि तत्र रूपत्वं इत्युक्ते जातिः सर्वदा तु क्षणद्वयमेव तिष्ठति तदा यदि ज्ञानं स्वीकुर्मः अपेक्षा बुद्ध्या ज्ञानं क्षणत्रयं तिष्ठति खलु क्षणद्वयमिति कथं वक्तुं शक्यते अतः क्षणत्रयमपि तिष्ठति खलु इत्युक्ते तत्र चतुः क्षण अवस्थाय पदार्थवृत्तित्वं नास्ति त्रिक्षणावस्थाय वृत्तित्वं तु ज्ञाने वर्तते एव अपेक्षा बुद्ध्या वर्तते एव ये पदार्थाः तादृशजातिवृत्तयः येषु चतुः क्षण अवस्थाय वृत्तित्वं नास्ति नास्ति अतः ते क्षणिकः रूपरसगन्धस्पर्शसंख्यापरिमाणादयः एवं वा तेषां क्षणत्रयमेव स्थायित्वं वा इत्युक्ते नास्ति ते चतुः क्षणपर्यन्तमपि तिष्ठन्ति सर्वदा तिष्ठन्ति अधिकमपि तिष्ठन्ति चतुः क्षण अवस्थायि चतुः क्षण वृत्तिजातिः ज्ञानत्वजातिः
किमर्थं स्वीकृतं ज्ञानं किमर्थं न स्वीकृतम् इत्युक्ते ईश्वरप्रत्यक्षे ईश्वरज्ञानं सर्वदा वर्तते ईश्वरप्रत्यक्षे आत्मनः विषयस्य ब्रह्मा परमात्मा इत्युक्ते चेत् ईश्वरज्ञानं सर्वदा वर्तते ईश्वरस्य ज्ञानम् इच्छाति सर्वदा एव वर्तते खलु तत्र नित्य चतुःक्षणवृत्त्यवस्थायै जाति तत्र वर्तते त्रिक्षणावस्थायै न भवति यतः अपेक्षा विद्या ज्ञानत्वं तत्र यदि क्षणत्रये नश्यत्येव खलु अतः तत्र किं भवति ईश्वरप्रत्यक्षे स तु नित्यम् अतः चतुःक्षणवृत्ति आवृत्तिजातिः एव भवति ज्ञानत्व क्षणवृत्ति आवृत्तिजातिः एव भवति ज्ञानत्वजातिः इच्छात्वकृतित्वमपि नास्ति अतः चतुःक्षणवृत्तिजन्य तदवृत्तिजाति जन्यम् इत्युक्ते ज्ञाने ज्ञानत्वं जन्यपदार्थं तु सर्वं क्षणद्वयमेव तिष्ठति इति कारणात् लक्षणे समन्वयार्थम् ईश्वरे लक्षणस्य समन्वयार्थं यः चतुःक्षणपर्यन्तं न स्थास्यति तादृशजातिमत्वं तत्र स्वीकृतम् आसीत् ईश्वरे ईश्वरज्ञानस्य सर्वदा स्थायित्वात् चतुःक्षणवृत्तित्वात् ज्ञानस्य तद्वृत्तित्वात् जन्य इति पदस्य तत्र आवश्यकता तत्र वर्तते अत एव तदनन्तरं यदि चतुःक्षणवृत्तिजन्य आवृत्तिजातिमपि विशेषगुणवत्वम् इति वदामः ज्ञानत्वजातिम् आदाय तद्वान् विशेषगुणः ज्ञानं भवति तद्वत् विशेषगुणः ज्ञानं भवति तद्वान् आत्मा इति वक्तुमेव समन्वयार्थं त्रिक्षणवृत्तिः इति न वदति चतुःक्षणवृत्तिजन्य आवृत्तिजातिमत् विशेषगुणवत्वम् इति ग्रन्थकारः चतुःक्षणवृत्ति आवृत्तिजातिः इच्छात्मजातिः तदीया इच्छा जीवात्मनि ईश्वरी च लक्ष्यतावच्छेदकम् आत्मा आकाश अन्यतरत्वं भवति इति बुद्धौ निधाय तेषां साधन्यं गन्धकार्यं तत्र एवम् उक्तम् अस्ति किन्तु वयं वदामः कारिकायां किम् अस्ति आकाशशरीरिणाम् इति खलु उक्तं तदा ईश्वरः शरीरः न भवति खलु साधारणम् आकाशजीवयोर्मध्ये एव वर्तते खलु जीवे वर्तमानाः विशेषगुणाः तु ज्ञानम् इच्छा बुद्धिः प्रयत्नः द्वेषः सुखं दुःखं धर्म सर्वमपि वर्तते खलु इति ईश्वरं यदि उद्दिशामः तदा तस्मिन् तु ज्ञानम् इच्छा बुद्धिः इति त्रयमेव वर्तते ते तु नित्यरूपेण वर्तन्ते अतः त्रयाणाम् एकः एव अस्मिन् लक्षणे स्वीकरणीयं भवति ज्ञानं वा इच्छा वा बुद्धिः वा स्वीकरणम् अस्मिन् लक्षणे अस्माकं लक्षणे स्वीकरणीयं भवति यदि त्रिक्षणवृत्ति आवृत्तिजातिमत् विशेषगुणत्वम् इति लक्षणं वदामः ईश्वरगुणाः त्रिक्षणवृत्तिगुणाः एव भवेयुः अवश्यं त्रिक्षणवृत्ति तु ईश्वरगुणेषु वर्तते एव सर्वदा नित्यत्वात् तेषां नित्यत्वात् अतः जीवे तु समन्वयः भवति यतः जीवे द्वेषं सुखं दुःखम् आदि क्षणद्वयावस्था एव भवति क्षणद्वयानन्तरं न तिष्ठति तत्र त्रिक्षणवृत्तिगुणाः इति वक्तुं शक्यते अतः त्रिक्षणवृत्ति आवृत्तिजातिमत् भवति जीवे गुणः किन्तु ईश्वरे भवति वा न भवति अतः ईश्वरे समन्वयार्थमेव जातिमत् तज्जातिमत् इत्युक्ते ज्ञानत्व इच्छात्व द्वेषित्व एव स्वीकुर्मः चेत् द्वेषादिकं तु ईश्वरे नास्ति एव अतः इच्छात्वं ज्ञानत्वम् एतत् जातिः जन्यजातिः क्षणद्वयावस्था एव भवति अतः तत्र अतिव्याप्तिवारणार्थम् ईश्वरे लक्षणस्य अतिव्याप्तिवारणार्थमेव चतुःक्षण अवस्थायै इति उक्तम् चतुःक्षण इत्यत्र जन्यत्वम् उक्तम् जन्यत्वांशं विना ईश्वरे समन्वयः न भवति किन्तु जन्यत्व ज्ञानत्वजातिः त्रिक्षणवृत्ति वृत्तिजातिः एव भवति अपेक्षा विद्या त्रिक्षणस्थायी इति कारणात् अन्यम् आदाय तु जन्यत्वम् इति नावश्यकम् यदि ज्ञानम् इच्छा न स्वीकुर्मः यदा अन्यं द्वेषः प्रयत्नः सुखं दुःखम् इत्यादिकं स्वीकुर्मः क्षणद्वयायामेव तिष्ठति इति कारणात् तत्र जन्यत्वम् इति वक्तुमपि आवश्यकम् ईश्वरे समन्वयार्थमेव जन्यवृत्तिमत् इति उक्तम् आवश्यकम् अन्यथा केवलं जीवात्मनेव वयं समन्वयं स्वीकुर्मः तत्र जन्यत्वमपि न आवश्यकः
तथापि ग्रन्थकारः चतुर्भुक्षण इति चतुर्क्षणमेव स्वीकृत्य अग्रे सरति। विशेषपदस्य आवश्यकता अस्ति वा? यदि जीवे समन्वयः आकाशशरीरिणाम् इत्युक्ते संख्या सम्यक् उक्तम्। आम्, भवता सम्यगेव पृष्टं। यतः संख्यापरिमाणं स्वीकर्तुम् आवश्यकता नास्ति। यतः परिमाणं क्षणत्रयं तिष्ठति, चतुर्क्षण अवस्थायि तु नास्ति खलु। आकाशे आत्मने विभुपरिमाणे परममहत्परिमाणं तद् आवृत्तिजातिः संख्यात्वम् एकत्वं परिमाणत्वं न भवति। तेषु वर्तते एव एतत् सर्वे। आवृत्तिजातिः न भवति। तद् वृत्ति आवृत्तिजातिः एव खलु लक्षणे अस्ति। समन्वयः जातिः वृत्तित्वजातिः नास्ति खलु। वृत्तित्वजातिः ये वर्तन्ते, यतः परिमाणं क्षणत्रयं तिष्ठन्ति, विभुपरिमाणे परममहत्परिमाणम् एवं तद् आवृत्तिजातिः न भवति। तद् वृत्तिजातिः वृत्तित्वमेव तत्र वर्तते। चतुःक्षणवृत्तेः परिमाणम् एकत्वं सर्वे अपि वर्तते। अतः विशेषपदस्य आवश्यकता नास्ति। विशेषगुणम् इति वक्तुम् आवश्यकता नास्ति। किन्तु कुत्र वर्तते विशेषपदस्य आवश्यकता इत्युक्ते वदति ग्रन्थकारः। रूपरसादे अस्तु चतुःक्षणं वृत्तिजातिमन्तः न आवृत्तिजातिमन्तः न रूपरसादयः यदि स्वीकुर्मः ते तु चतुःक्षण वृत्ति आवृत्तिनः वा न। ते तु कालान्तरे तिष्ठति, दशमासमपि तिष्ठति, मासद्वयमपि तिष्ठति। अतः ते चतुःक्षण वृत्ति आवृत्तिजातिमन्तः न वृत्तिजातिमन्तः एव भवति। अतः तत्र अतिव्याप्तिः न भवति। यदि द्वित्वत्वजातिः अपेक्षा बुद्ध्या उत्पद्यते, अग्रिमक्षणे नश्यते, तृतीयक्षणे द्वित्वमपि अपेक्षा बुद्ध्या सह नश्यते, ततः चतुःक्षणवृत्तिपदेन द्वित्वं धर्तुं न शक्यते। यदा तिष्ठति न तावत् पर्यन्तं चेत् घटात्मने द्वित्वम् आदाय अतिप्रसक्तः भवेत् इति पूर्वपक्षः। अत्र एव विशेषपदस्य आवश्यकता। यदि विशेषगुणत्वम् इति वदामः वयं, तदा विशेषगुणः द्वित्वे नास्ति। अतः तत्र अतिप्रसक्तिः वारिता वर्तते। यदि आकाशजीवयोः जीवात्मनोः एव साधनं वदामः, तदा जन्येति पदं न देयं भवति। द्वेषत्वादिकम् आदाय लक्षणसमन्वयं कुर्मः। परममहत्त्वस्य तादृशगुणत्वात् चतुर्दक्षिणे द्वित्वादीनामपि नास अभ्युपगमात्, द्वित्वादीनामपि तथात्वात् तद्वारणाय विशेषा इति पदं देयम् इति त्रिक्षणवृत्तित्वं वर्तते। अन्यदा यदि ज्ञानं न स्वीकुर्मः, इच्छां न स्वीकुर्मः, अन्यदा द्वेषादिकं स्वीक्रियते, त्रिक्षणवृत्ति आवृत्ति जातिमत् इति रक्षणं वक्तुं। जातिमत् अपि तत्र आवश्यकता नास्ति। त्रिक्षणवृत्तित्वम् इति वक्तव्यं तावत्। द्वेषत्वादिकम् आदाय आत्मनि एवं लक्षणसमन्वयः कर्तुं शक्यते इति ग्रन्थकारः उक्तम् आसीत्। धन्यवादः।